श्रीगणेशाय नमः। शृणुष्व मुनिशार्दूलसूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम्। ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः। जिह्वा मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वागं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके। दधाति यः करे तस्य वशगा सर्वसिद्धयः। सुखातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। इति सूर्यकवच सम्पूर्णम्। श्रीगणेशाय नमः। शृणुष्व मुनिशार्दूलसूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम्। ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः। जिह्वा मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वागं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके।
दधाति यः करे तस्य वशगा सर्वसिद्धयः सुखातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति इति सूर्यकवच सम्पूर्णम्। श्रीगणेशाय नमः। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम् दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणि पातु वदनं वेदवाहनः जिह्वा मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वागं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगा सर्वसिद्धयः सुखातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति इति सूर्यकवच सम्पूर्णम्। श्रीगणेशाय नमः। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम् दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणि पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणि पातु वदनं वेदवाहनः जिह्वा मे मानदः पातु
सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगा सर्वसिद्धयः। सुखातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। इति सूर्यकवच सम्पूर्णम्। श्रीगणेशाय नमः। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम् दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः। जिह्वा मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वागं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगा सर्वसिद्धयः। सुखातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। इति सूर्यकवच सम्पूर्णम्। श्रीगणेशाय नमः। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम् दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं
लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगा सर्वसिद्धयः। सुखातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। इति सूर्यकवच सम्पूर्णम्। श्रीगणेशाय नमः। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम् दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः। जिह्वा मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वागं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगा सर्वसिद्धयः। सुखातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। इति सूर्यकवच सम्पूर्णम्। श्रीगणेशाय नमः। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम् दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये। शिरो मे भास्करः पातु ललाटे मे मितद्युतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः।
वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वागम सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगा सर्वसिद्धयः सुखातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति इति सूर्यकवच सम्पूर्णम्। श्रीगणेशाय नमः। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम् दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणि पातु वदनं वेदवाहनः जिह्वा मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वागम सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगा सर्वसिद्धयः सुखातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति इति सूर्यकवच सम्पूर्णम्। श्रीगणेशाय नमः। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम् दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये शिरो मे भास्करः पातु ललाटे मे मितद्युतिः
श्रवणे वासरेश्वरः घ्राणं धर्मघृणि पातु वदनं वेदवाहनः जिह्वा मे मानद पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वागं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगा सर्वसिद्धयः सुखातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति इति सूर्यकवच सम्पूर्णम्। श्रीगणेशाय नमः। शृणुष्व मुनिशार्दूलसूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम् दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरये शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणि पातु वदनं वेदवाहनः जिह्वा मे मानद पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वागं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगा सर्वसिद्धयः सुखातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति इति सूर्यकवच सम्पूर्णम्।